परमात्मने नमः। श्रीमद्भगवद्गीता अथ पञ्चदशोऽध्यायः। श्रीभगवानुवाच। ऊर्दौ मूलमदशाखम् अश्वत्थं प्राहुरौ ययम् छन्दांसि यस्य परिणानि यस्तं वेद स वेदवित् अदर्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृत्ता विषयप्रवालाः अथश्च मूलानि न सन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चा चादीर्न च सम्प्रतिष्ठा अश्वत्थमेनं सविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदन्तत्परिमार्गितव्यं यस्मिन् गतान् निवर्तन्ति भूयाः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणि निर्मान मोहा जित संग दोषा अध्यात्मनित्या विनिवृत्त कामाः ध्वन्धैर विमुक्ता सुख दुख संगैर गच्छन्ति मूढ़ा पद्मौ ययन्तत् न तद्भासयते सूर्यो न शशांको न पावकः यद्गत्वा न निर्वन्तन्ते तद्दाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यचाप्युत्क्रामति शरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनञ्च रसनं ग्रानमेव च अधिष्ठाय मनश्चायम् विषयानुसेवते उत्क्रामन्तं स्थितं वापि भुजानं वा गुणान्वितं विमुडानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्युवस्थितम् यतन्तोऽपि क्रात्मानो नैनं पश्यन्ति चेतसः यदातिगतं तेजो जगद्भासयतेऽखिलं यचन्द्रमसि यचागनो ते तत्तेजो विधिमामकम् गामा विषय च भूतानि दारया मह्यहमोजसा पुष्णामि चौषधी सर्वास् सोमो भूत्वा रसात्मकः अहं वैश्वनरो भूत्वा प्राणिनां देहमाश्रितः प्राणापान समायुक्तः पञ्चाम्यह्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मतस्मृतृज्ञानमपोहनं च वेदश्च सर्वैरहमेव वेद्यो
वेदांत कृत वेद विदेव चाहम। द्वाविमौ पुरुषो लोके शरश्चाशर एव च शरः सर्वाणि भूतानि कूटस्थो क्षर उच्यते। उत्तमः पुरुषस्तौ नियः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य विवर्त्यो यय ईश्वरः। यस्मात् शरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः। यो मामेवमसम्मूढो जानाति पुरुषोत्तमम् सर्वविद्वजति मा सर्वभावेन भारत। इत्युगुहित मम शास्त्रम् इदमुक्तं मया नग। एतद्बुद्धवा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तम योगो नाम पञ्चदशोऽध्यायः।